नमस्ते प्रियप्रेक्षकाः। अत्र अहं श्रीमद्वेदव्यासेन विरचितायाः भगवद्गीतायाः अर्जुनविषादयोगमिति प्रथम अध्यायात् समुद्रतः 45 श्लोकः पठामि। अहो बदमहत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः। अथ श्लोकस्य अस्य पदच्छेदः। अहो बद महत्पापं कर्तुं व्यवसिताः वयं यद् राज्यसुखलोभेन हन्तुं स्वजनम् उद्यताः। अथ श्लोकस्य अस्य अन्वयः। अहो बद वयं महत्पापं कर्तुं व्यवसिताः यद् राज्यसुखलोभेन स्वजनं हन्तुम् उद्यताः। अथ श्लोकस्य अस्य सारांशः। हे जनार्दन, कुलधर्महीनात् राज्यसुखानां लोभात् बन्धुजनान् हन्तुम् उद्युक्ताः वयं महापापमेव आचरामः। अहो बद कष्टम्। इत्येव श्लोकस्य अस्य सारांशः। धन्यवादः।